मधुमानो नस्पति मधुमागम अस्वसूर्यः पाद्विनावो भवन्तुना ॐ रुद्राय नमः मधुना स्नपयामि स्वादुभवस्य दिव्यायन्धने स्वादिन्द्राय भवेदुनाम्ने स्वादुमित्राय वरुणाय वायवे बृहस्पते मधुमागम अराभ्यः श्रीरुद्राय नमः स्नपयामि ॐ श्रीरुद्राय नमः पञ्चामृतान् प्रवर्तयामि ॐ सिन्दूरम् आभो विश्वयो भुवस्वानभूते ददादनमयेरनागच्छते योगधर्मतमो रसतस्य धारयते हानः तदवीरवनादरस्वरं आभो यस्य चयाय सिन्वता आभो जनेन्द्रनः रुद्राय नमः रुद्राय नमः पदोदकेन स्नपयामि नमस्ते रुद्रमन्यवभूतो दशभे नमः नमस्ते अस्तु धन्वने भावुभ्यामदते नमः यादशिवदमां विवं बभूवदे धनुं शिवाजव्यायादवदयानो रुद्रमृया याति रुद्रशिवा धनुरघोषा पापकाभिनी अयामस्तनुभातन्तमया गिरिसन्ताजिगागवी यामिषं गिरिसन्दहस्ते विवरस्य स्तभे शिवाञ्झिरिताङ्कुरमायेकं देवं जगत् शिवेन वदतात्वां गिरिताच्च वदामसि यतां सर्वमिज्जगविक्ष्मगं सुमन अवद अद्य भोदविभक्तां प्रथमो दैव्यो विदग् अयं यच्च सर्वां शम्भयं सर्वा च दुरान्यः अव्यस्ताम्र अरुणबुधभोवृषमङ्गलः वेदे भागं रुद्राविरो रिक्षरितादहस्रातु वैशाखं वेदैमहे अव्यो वदत्परिनीरग्रीवो विलोहितः उतैरं भोवा अदृहन्नदृन्मदहार्यः उतैरं विश्वाभोगानष्टोदयादिनः नमो अस्तमेनग्रीवाय सहस्राक्षाय मीलिते आदो ये अस्य हत्वानोऽहं देभ्यो कर्णमः त्वं जगन्मनस्त्वं योरात्मयोध्यां याच्छते अस्तशवहं परावां भगवो वप अवदत्यधनस्त्वहं सहस्राक्षहृदेषु ते निःश्रीविहल्यानामुपशिवो नर्मणो भव युज्यं धनुजवर्धिनो विकल्योषानुभागं वद अनेकन्नवेदमहापुरुषगङ्गतिः या देहे दरुहे विष्टमहस्ते बभूवदे धनुः तयास्मान् विश्ववस्वमिक्ष्मया परिभुजं नमस्ते अस्त्वायूराय नारदाय विष्णवे उभाभ्यामुदे नमो बाहुभ्यां दवृन्धने परिदे तन्वनाये तरस्मान्नक्तविस्वतः आदो ये युस्तवारे अस्मिन् निवेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरां भगाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय स्वादिवाय देवन्महादेवाय नमः नमो हिरण्यभ
रोहिताय स्तपतये वृक्षाणां पतये नमो नमो इन्द्रनेवानिजाय गत्यानां पतये नमो नमो वन्ते आर्यवस्वरौषधीनां पतये नमो नमो क्षेयगोतायाघ्रन्मयदेवतीनां पतये नमो नमो कृष्णगीताय धावृत्वनां पतये नमः नमः व्याधिनां पतये नमो नमो रुहाय नन्दिनेस्तेनानां पतये नमो नमो गन्धिर्मदेवकराणां पतये नमो नमो वञ्जदेवरिवञ्जदे सायूनां पतये नमो नमो निदेवदेवरिजरायारण्यानां पतये नमो नमो विराभिभ्यो मुष्णदां पतये नमो नमो श्रीमद्यो नत्सञ्जरभ्यवृन्दानां पतये नमो नमो श्रीजराजवृन्दानां पतये नमो नमो श्रीमद्यो बन्धाभिभ्यक्षभो नमो नमः बन्धनेभ्य प्रजदधानेभ्यक्षभो नमो नमः विद्यभ्यो विस्त्रजाभ्यक्षभो नमो नमः सर्भ्यो विद्यभ्यक्षभो नमो नमः वीरेभ्यदयानेभ्यक्षभो नमो नमः स्वभद्भ्यो जाग्रभ्यक्षभो नमो नमः पुष्पभ्यो धावभ्यक्षभो नमो नमः सभाभ्य सभावभ्यक्षभो नमो नमस्तेभ्यस्वभ्यक्षभो नमः नमः व्याधिनेभ्यो विविध्यन्तेभ्यक्षभो नमो नमः व्यजगं हरिभ्यक्षभो नमो नमो कृस्तेभ्यो कृष्णभरिभ्यक्षभो नमो नमो गादेभ्यो व्रातभरिभ्यक्षभो नमो नमो धनेभ्यो धनभरिभ्यक्षभो नमो नमो विरूपेभ्यो विश्वरूपेभ्यक्षभो नमो नमः हव्यः फुल्लभेभ्यक्षभो नमो नमो दिभ्योर्देभ्यक्षभो नमो नमो देभ्यो वरदिभ्यक्षभो नमो नमो धेनाभ्यक्षभो नमो नमो क्षत्रभ्य इन्द्रियीत्रभ्यक्षभो नमो नमः कक्षभ्यो हृदयालेभ्यक्षभो नमो नमो पुरालेभ्य कर्मालेभ्यक्षभो नमो नमो कुञ्जिष्टेभ्यो निदालेभ्यक्षभो नमो नमो शुभभ्यो धन्वगुभ्यक्षभो नमो नमो मृगयुभ्यस्वनिभ्यक्षभो नमो नमः स्वभ्यस्वपदिभ्यक्षभो नमः नमो भवाय च रुद्राय च नमः सर्वाय च वरुपदे नमो नीलजीवाय च विगन्धाय च नमः जगद्दीने च युक्तवेदाय च नमः सहस्राक्षाय च गतबन्धने च नमो नीलिताय च विदिष्टाय च नमो नीलुष्टमाय च हिमदे च नमो रस्वाय च वामनाय च नमो बृहते च वरिष्ठये च नमो वृद्धाय च नमो धने च नमः गिर्याय च वृगणाय च नमः महादवेदाय राय च नमः तेज्याय च वीर्याय च नमः भूत्याय च संज्ञाय च क्रोधस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरजाय च नमो मध्यमाय च वैभाय च नमः शून्याय च विद्याय नमः भोग्याय च प्रज्वल्याय नमः ह्याय च हेमाय च नमो भर्याय च कल्याय च नमो भोग्याय च वदान्याय च नमो वन्याय च गच्छाय च नमः सर्वाय च सर्वाय च नमः आयुधेनाय च आयुरताय च नमो दूराय च वरिन्धवे च नमो भगिने च वधूजिने च नमो भूमिने च कवचिने च नमो रूपाय च रूपहेनाय च नमः बन्धुभ्याय च नान्याय च नमो स्मरे च बन्धुजाय च भूताय च सहिताय च नमो जन्मजीने ज्येष्ठदेवते च नमः श्रेष्ठने च वेदायुधने च नमः स्वायुधाय च सुधन्वने च वैद्याय च भक्त्याय च नमः भाव्याय च नीत्याय च नमः भूभ्याय च सरस्याय च नमः नाभ्याय च वैकुण्ठाय च नमः भूत्याय च वद्याय च नमः वर्षाय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नमः हेन्द्रियाय च रत्याय च नमः वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमः साम्राय च हरुणाय च संध्याय च भूपदे च नमः उग्राय च हेमाय च नमः देवधाय च सुदेवदाय मन्त्रे च अनियते दृष्टेभ्य हरिकेशेभ्य नमस्काराय नमः सम्भवे च मयो भवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः वीर्याय च भूर्याय च नमः भार्याय च भार्याय च नमः प्रणाय च उत्तरणाय च नमः
नामादेर्मारोमो येषां किञ्चनानुवद यादे रुद्रशिवा गणो शिवा विश्वाहा वेदति शिवा रुद्रस्य भेददिवयानो मृडजीवगे इमागं रुद्राय तपसे गबद्धिने क्षयद्वीराय प्रपरामहे मदिम् यथामकं बद्धिपदे चतुष्पदे पुष्टं पुष्टं घ्रामे अस्मिन्ननातुरन् दानो रुद्रो गणमयस्वजिक्षयद्वीराय मनसा विधेमधे यत्सन्तयोच्यमनुराय देवस्यामदपरुद्रप्रणीतौ मानो महान्तवदभानद्गम्हानस्कन्दवदहानुक्षितं मानो भजेरुदरमोदमातरुदीयमानस्वनुरुद्ररीरितः मानस्तो यदनयमायुष्यमानो गोष्यमानस्वेदरीरित वीरान्मानो रुद्रभामीरवरीरविश्वमन्दो नमगाविजेमदे आरास्ते गोग्नपुतपूरुषाग्ने क्षयद्वीराय नमस्मेते अस्तु रक्षाजनलिकदेवा भूजथा जनजन्मयश्च सुईवृतं जर्तसं विपानं मृगन्मभीमोप अन्तमुद्रम् उदाहरित्रीरुद्रस्तमानो हन्यन्त्यस्मिन् वन्द्वसेना हरिणो रुद्रस्य हेतुर्णत्वपरिद्वेदस्य ऋणतिरकाशो अवस्य रामजवभ्यस्तनुस्वनेढवस्तोकायतमयाय मृदयां नीरुष्टमजवदमशिभो मनोभव परणे वृक्षहायुधं हिताय कृतं भगानः कर्पिनाकं जभ्रदागिः विकृतिविलोहितनमस्तेऽस्तभगवः यास्ते सहस्राकं एतयो अन्यमस्मिन्यवन्दतः सहस्राणि सहस्रादमाहोसहेवासानीजातं भगवहं पराधीनमुखाकृतीं सहस्राणि सहस्रतो ये रुद्राणि भूम्नाम् येषाकं सहस्रयोजने पदं पाविन्मति अस्मिन् महाभ्यर्मये अन्तरिक्षे भवाहरि नीलग्रीवाजीगण्डाः सर्वासाक्षमाजरः नीलग्रीवाजीगण्डदिलहं रुद्रावस्त्रितः ये वृक्षेषु वृक्षिञ्जरणीलग्रीवयोहितः ये भूतानामधिपदशो विघातकबद्धिनः ये हन्येषु विविध्यन्ति पात्रेषु जगतो जनानन् बतां बलिरक्षयैव हृदयमुद्युतः ये तीर्थानि वृतवन्यकावन्तो निरङ्गिनः एतावन्तच्च भूयागं तदिशो रुद्रादितिस्थिरे येषागं सहस्रयोजने वदन्वन्मति नमो रुद्रेभ्ये दिव्यां ये हन्तरिक्षये दिवि येषामन्नं धातो वर्षनिर्वस्तेभ्यो धज प्राचीदश दक्षिणा धज प्रतीचीततो दीति तदो वृत्तेभ्यो नमस्ते मृडयन्तु देयं विष्णो यच्च नोते स्थितं ओजं वेददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं पूर्वारुतमबन्धनात् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो औषयवोषाधीषु यो रुद्रो विश्वा भुवना विवेक तस्मै रुद्राय नमो अस्तु नमोऽस्तयः शुशूषुधन्वयो विश्वस्य क्षयति हेतुदस्य यक्षामहेशं मनसाय रुद्रं नमोऽभिदेवमुदुरं नृपस्य अयं मे अस्तु भगवानयं मे भगवत्तरः अयं हे विश्वदेवजो यागं शिवानिमर्शनः एते सहस्रमयुतं भागा मृत्यो मत्यायन्तये तान्यज्ञस्य मायया सर्वानविजामये मृत्युवे स्वाहा
मे चित्तं च मे आदितं च मे वाक्ष मे मनं च मे चक्षुं च मे श्रोत्रं च मे दक्षं च मे फलं च मे भोजश्च मे सहस्रम आयुश्च मे जरा च मे आत्मा च मे तनूच्छ मे कर्म च मे वर्म च मे ज्ञानी च मे सानी च मे गुरुधानं च मे शरीराणि च मे वैश्यं च मे आधिपत्यं च मे मह्यं च मे भामं च मे मं च मे भं च मे देवा च मे महिमा च मे वरिमा च मे वृदिमा च मे वर्षमा च मे द्रागुया च मे वृद्धं च मे वृद्धिं च मे सत्यं च मे वृद्धा च मे जगच्छ मे धनं च मे वदच्छ मे त्रिविच्छ मे क्रीडा च मे मोदच्छ मे गावं च मे जनिष्यमानं च मे सुखं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूरं च मे भव्यत्यं च मे सुखं च मे सुभदं च मे बुद्धिं च मे बुद्धिं च मे सुप्तं च मे क्लुप्तिं च मे मतिं च मे सुमतिं च मे तं च मे मयं च मे प्रियं च मे अनुकामं च मे कामं च मे सौमनतं च मे भद्रं च मे ध्रेयच्छ मे सत्यच्छ मे यशच्छ मे भगच्छ मे ध्रुवें च मे इन्द्रा च मे स्वाद मे क्षेमं च मे धृतिं च मे विश्रां च मे महं च मे ब्रह्मं च मे ज्ञात्रं च मे सोच्छ मे पशोच्छ मे देहं च मे लयं च मे ऋतं च मे अमृतं च मे यक्ष्मं च मे नामायं च मे जीवातुं च मे दीर्घायुत्वं च मे मनित्रं च मे अभयं च मे सुखं च मे धैर्यं च मे दोषा च मे धृतिं च मे भूतच्छ मे नृपा च मे पयच्छ मे रथच्छ मे घृतं च मे घृतं च मे मधु च मे दग्धिश्च मे दपीतिं च मे कुटिं च मे पुष्टिं च मे जैत्रं च मे औद्भिद्यं च मे ह्रीं च मे राजं च मे वृष्टं च मे भुष्टं च मे भुज मे प्रभुज मे बहुज मे भूयं च मे भूधं च मे भूधतरं च मे क्षिरं च मे भूयावां च मे अन्नं च मे अक्षं च मे ध्यायां च मे निमां च मे मातां च मे तिलां च मे मुद्गां च मे कल्वां च मे गोधूमां च मे मधुरां च मे प्रियवं च मे नवं च मे श्यामागां च मे निवारां च मे माच मे मृत्तिका च मे गिरियच्छ मे पर्वताच्छ मे जगताच्छ मे वनस्पतियच्छ मे हिरण्यं च मे यच्छ मे देशं च मे प्रभुच्छ मे श्यामं च मे लोहं च मे घ्निं च मे आवच्छ मे वीरुधं च मे औषधयं च मे पुष्पवन्द्यं च मे पुष्पवत्यं च मे ग्राम्यां च मे भगवारण्यां च यज्ञेन कल्बन्धाम् तं च मे नित्यं च मे भूतं च मे भूतिं च मे वसुध मे वसतिं च मे धर्म च मे शक्तिश्च मे दच्छ मे हेमच्च मे तिच्छ मे गतिश्च मे अग्निं च मे इन्द्रं च मे धूमं च मे इन्द्रं च मे पिता च मे इन्द्रं च मे सरस्वतीं च मे इन्द्रं च मे पूषां च मे इन्द्रं च मे बृहस्पतिं च मे इन्द्रं च मे मित्रं च मे इन्द्रं च मे वरुणं च मे इन्द्रं च मे त्वष्टा च मे इन्द्रं च मे पापां च दाता च मे इन्द्रं च मे विष्णुं च मे इन्द्रं च मे अश्विनौ च मे इन्द्रं च मे मरुतच्छ
वत्सने स्वामकमे सोमच्छने यजुच्छने दीक्षाजने तपच्छने ऋतुच्छने वदन्ते होरात्र्योः रुष्य वृहन्तरिञ्चने यज्ञे गौवन्दयामाः गर्भाचने वत्साचने त्रयीचने त्रयीचने यमादञ्जने नित्योजीचने पञ्चाजीचने पञ्चजीचने द्विवत्सने द्विवत्साचने तुल्यमादञ्जने द्वैधोजीचने पत्तमादञ्जने औषधीचने वृक्षाचने वदाचमरुगभच्चने देहच्चने ध्याञ्जन देहच्च आयुर्यज्ञेन गौबन्धां प्राणो यज्ञेन गौबन्धामापानो यज्ञेन गौबन्धाम ज्ञानो यज्ञेन गौबन्धामहं चक्षुर्यज्ञेन गौबन्धां रोत्रयज्ञेन गौबन्धामः मनो यज्ञेन गौबन्धां वाग्यज्ञेन गौबन्धामः यज्ञेन गौबन्धां यज्ञेन गौबन्धामः एकादने तिस्रश्चने पञ्चदने सप्तदने नवदने एकादशने त्रयोदशदने पञ्चदशदने सप्तदशदने नवदशदने एकविंशतिदने त्रयोदशविंशतिदने पञ्चधिकविंशतिदने सप्तधिकविंशतिदने नवविंशतिदने एकत्रिशतदने त्रयोत्रिशतदने चतुस्रञ्चमे अष्टौचमे द्वादशदने षोडशदने त्रिकंशतिदने चत्वारिकशतिदने धात्रिकदञ्चमे अष्टादिकदञ्चमे अष्टादिकदञ्चमे चतुसप्तादिकदञ्चमे अष्टादशमादिकदञ्चमे वादश्च वृगश्च ऋश्च ऋतश्च सुभश्च स्मूषाच पुष्टियच्छान्तियनच्छान्त्यह्निश्च भुवनञ्च भुवनञ्चादिपरिञ्च ॐ यज्ञोपवीतम् ॐ ज्येष्ठाय नमः यज्ञेशयज्ञयुक्तं च तपदेवनस्तुतां यज्ञसूत्रं प्रदिश्यामि शोभन्तो उत्तरीयकं श्रीपञ्चपरेश्वरस्वामिने नमः यज्ञोपवीतं समर्पयामि अक्षन्दं समर्पयामि आभरणं रुद्राय नमः नागाभरणविश्वेचन्द्राब्धकृतं मस्तक आद्यवेश्वरव्रतं भरणं विभो श्रीपञ्चपरेश्वरस्वामिने नमः आभरणं समर्पयामि ॐ गाय नमः श्रीगन्धं देवयच्छामि महापरमेश्वर कस्तूरि कुङ्कुमो वेदं शिवासूक्तं विजद्धया श्रीपञ्चपरेश्वरस्वामिने नमः श्रीगन्धादिपरिमलद्रव्यं समर्पयामि మన పువ్వులు కూడా ఉంటాయి చూడు ఇంటి దగ్గర మన పువ్వులు ఉంటాయి చూడు అక్షరో జిహ్వాభవేన స్వాభావేన శ్రీగురుస్వమేశ్వర శ్రీగురుస్వమేశ్వర శ్రీపంచప్రాణస్వామినే నమః బలక్షింతాం సమర్పయామి ఓం బలవిక్రమాయ నమో నమః సుగంధి పుష్పాది ज्ञानयोगात्कटं वन्देन्द्रं पुष्पमारान्तनीलकण्ठगवानवो श्रीवेङ्कटेश्वरस्वामिने नमः पुष्पबिल्वदलानि समर्पयामि
महेश्वराय नमः पादं पूजयामि ॐ ईश्वराय नमः गङ्गौ पूजयामि गङ्गौ पूजयामि ॐ रामरूपाय नमः जाननी पूजयामि हराय नमः गुरु पूजयामि पुरान्तकाय नमः ॐ पूजयामि भवाय नमः कलिं पूजयामि व्याघ्रमाम्भरधराय नमः नाभिं पूजयामि वक्षस्थब्रह्माण्डाय नमः रुद्रं पूजयामि गौरीमनप्रियाय नमः मौर्यं पूजयामि विनायिने नमः पूजयामि नागावृतं मृदुगन्धाय नमः भुजौ पूजयामि श्रीकण्ठाय नमः गन्धं पूजयामि रूपाक्षाय मुखं पूजयामि त्रिनेत्राय नमः नेत्रान् पूजयामि रुद्राय मललाटं पूजयामि सर्वाय नमः पूजयामि चन्द्रमौल्ये नमः मौलिं पूजयामि अर्धनारीश्वराय नमः तनं पूजयामि श्रीवज्रप्राणेश्वरस्वामिने नमः सर्वलिङ्गानि पूजयामि ॐ शिवाय नमः ॐ महेश्वराय नमः ॐ शम्भवे नमः ॐ विनायिने नमः ॐ त्रिशूलेकराय नमः ॐ भरमदेवाय नमः ॐ विरूपाक्षाय नमः ॐ गवद्धिने नमः ॐ नीललोहिताय नमः ॐ शङ्कराय नमः ॐ शूलवाने नमः ॐ चत्वाङ्गिने नमः ॐ विष्णुवल्लभाय नमः ॐ शिवविष्टाय नमः ॐ दिगानाथाय नमः ॐ श्रीकण्ठाय नमः ॐ भक्तवत्सल्याय नमः ॐ भवाय नमः ॐ सर्वाय नमः ॐ त्रिलोकेशाय नमः ॐ श्रीकण्ठाय नमः ॐ शिवप्रियाय नमः ॐ उग्राय नमः कपालिने नमः ॐ आमारये नमः ॐ अन्धकासुरशूधनाय नमः ॐ गङ्गाधराय नमः ॐ ललाटाक्षाय नमः कालकालाय नमः कृपानिधये नमः ॐ भीमाय नमः ॐ वर्गहस्ताय नमः ॐ मृगपाने नमः ॐ जटाधराय नमः ॐ कैलासवासिने नमः ॐ कवचने नमः ॐ कठोराय नमः ॐ त्रिपुरान्तकाय नमः ॐ वृषङ्गाय नमः ॐ वृषभारुणाय नमः ॐ भस्मधूर्तविग्रहाय नमः ॐ स्वामप्रियाय नमः ॐ स्वरमायाय नमः ॐ त्रयमूर्तये नमः ॐ अनीश्वराय नमः ॐ सर्वज्ञाय नमः ॐ परमात्मने नमः ॐ सोमसूर्याग्निलोचनाय नमः ॐ अनिशे नमः ॐ यज्ञमायाय नमः ॐ सोमाय नमः ॐ पञ्चवक्त्राय नमः ॐ सदाशिवाय नमः ॐ विश्वेश्वराय नमः ॐ वीरभद्राय नमः ॐ गणानाथाय नमः ॐ प्रजापतये नमः ॐ हिरण्यरेतसे नमः ॐ दुर्धर्षाय नमः ॐ गिरीशाय नमः ॐ गिरीशाय नमः ॐ अनघाय नमः ॐ भृङ्गभूषणाय नमः ॐ बद्धाय नमः ॐ गिरितन्वने नमः ॐ गिरिप्रियाय नमः ॐ दिवाससे नमः ॐ वरनाथये नमः ॐ भगवते नमः ॐ प्रमदादिवाय नमः ॐ मृत्युञ्जयाय नमः ॐ सूक्ष्मतनभे नमः ॐ जगज्जातिने नमः ॐ जगद्गुरुवे नमः ॐ व्यामकेशाय नमः ॐ महादेवजनकाय नमः ॐ दारिविक्रमाय नमः ॐ रुद्राय नमः ॐ भूतपते नमः ॐ भानवे नमः वैद्युज्ञाय नमः दिगम्बराय नमः इष्टमूर्ते नमः अनेकात्मने नमः ॐ सात्विकाय नमः शुद्धविग्रहाय नमः ॐ शाश्वताय नमः गन्धप्रसवे नमः ॐ अजाय नमः पापविमोचकाय नमः ॐ मृढाय नमः पशुपते नमः ॐ देवाय नमः महादेवाय नमः अव्याय नमः ॐ हरये नमः ॐ भूषदन्तनिधे नमः अव्यक्राय नमः ॐ दक्षाध्वरहराय नमः ॐ दक्षध्वरहराय नमः ॐ हराय नमः ॐ भगनेत्रभिदे नमः ॐ अव्यक्ताय नमः ॐ सहस्राक्षाय नमः ॐ सहस्रपदे नमः ॐ अपवर्गप्रदाय नमः ॐ हनन्दाय नमः ॐ तारकाय नमः ॐ परमेश्वराय नमः शिव अष्टोत्तरनामपूज पुष्पाणि समर्पयामि नमस्करोमि ऐसे मक्खन ऐसे ॐ निगणपतये नमः निगणपदान्त्यकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः ॐ दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः सर्वाय नमः सर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः शिवाय नमः
पत्न्ये नमः महादेवाय नमः देवस्य पत्न्ये नमः ॐ श्रीवञ्जनेश्वर स्वामी देवताभ्यो नमः परिमलपत्रपुष्पाक्षन्तं समर्पयामि धूपम् ॐ बलाय नमः ददाङ्गं धूपमुख्यं गङ्गारञ्झारञ्जेशिदेशितं धूपं सुगन्धैपन्नं त्वां श्रीनियतो शङ्कर श्रीवञ्जनेश्वरस्वामी नमः धूपमाग्रापयामि ॐ बलप्रदाय नमो नमः योगीनां हृदयस्ते वज्ञानदीपान् करोषि वायुदीपो मया दत्तं गृह्यतां भक्तगौरवाः श्रीवञ्जनेश्वरस्वामी नमः दीपं दर्शयामि धूपदीपान् रुद्धाजमिं समर्पयामि नैवेद्यं सर्वभूतरमणाय नमः नैवेद्यं सत्त्वप्रोपेतं कृतभक्ष्यं प्रबन्धितं दत्यादे सम्प्रदास्यामि गृहाणपरमेश्वरान् श्रीवञ्जनेश्वरस्वामी नमः ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि यो न प्रचोदयात् ॐ सत्यं वरुन्तेन विद्यामि ॐ मृतमस्तुमृतोस्तन्नमसि ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ यानाय स्वाहा ॐ प्रदानाय स्वाहा ॐ समानाय स्वाहा मध्ये मध्ये वाणीं समर्पयामि अमृताधिकारमसि उत्तराभूषं समर्पयामि अस्तौ वृक्षालयं बाधं वृक्षालयं शुद्ध आर्यं समर्पयामि ताम्बूलं श्रीमनोन्मनाय नमो नमः ताम्बूलं भवतां देव अर्पयाम्यद्य शङ्कर योगीफलसमायुक्तं नागाबलिजलैर्युतं जलेर्युतं श्रीवञ्जनेश्वरस्वामी नमः ताम्बूलं समर्पयामि ताम्बूलसमानन्तरं शुद्ध आचमनं समर्पयामि नमस्करोमि निराजनम् अघोरेभ्यो घोरेभ्यो घोरघोरधरेभ्यो सर्वसर्वेभ्यो नमस्ते रुद्ररूपेभ्यः नीराजनमिदं देवकर्पूरमोदंवितं गृहाणपरमानन्दयेरम्बवरदायिकां श्रीवञ्जप्राणस्वस्वामी नमः कर्पूरनीराजनं दर्शयामि नीराजनानन्तरं शुद्ध आचमनं समर्पयामि ॐ मन्त्रपुष्पम् ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ॐ गाद्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् श्रीवञ्जप्राणेश्वरस्वामिने नमः आधारविन्दयो दिव्यसुवर्णमन्त्रपुष्पाञ्जलिं समर्पयामि पुष्पाणि समर्पयामि
आत्मप्रदक्षिणनमस्काराम् ईशानसर्वविद्यानामीश्वरर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मः शिवो मे अस्तु सदाशिवो पदे पदे सर्वतमो निकृन्तनं पदे पदे सर्वशुभप्रदायकं प्रदक्षिणं मुक्ति भक्ति युतेन चेतसा ओम करोमि मृत्युंजय रक्ष मां रक्षन्तु श्री पंचप्राणेश्वर स्वामिने नमः आत्मप्रदक्षिणनमस्कारान् समर्पयामि नमस्करोमि प्रार्थना नमस्कारान् नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यवदे अंबिकापदे उमापदे पशुपदे नमो नमः पदतर्पणम् भवं देवं दर्पयामि नीडोदंडी भवस्य देवस्य पत्यं दर्पयामि सर्वं देवं दर्पयामि सर्वस्य देवस्य पत्नीं दर्पयामि ईशानं देवं दर्पयामि ईशानस्य देवस्य पत्नीं दर्पयामि पशुपतिं देवं दर्पयामि पशुपतिदेवस्य पत्नीं दर्पयामि रुद्रं देवं दर्पयामि रुद्रस्य देवस्य पत्नीं दर्पयामि उग्रं देवं दर्पयामि उग्रस्य देवस्य पत्नीं दर्पयामि भेमं देवं दर्पयामि भेमस्य देवस्य पत्नीं दर्पयामि महान्तं देवं दर्पयामि महान्तं देवं दर्पयामि महतुदेवस्य पत्नीं दर्पयामि इति दर्पयित्वा अघोरादिभिः त्रिभिर्मान्त्री घोर तनूर्देवतिष्ठते ओम अघोरेभ्यो अघोरेभ्यो घोरघोरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशान सर्वविद्यानामीश्वरभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मः शिवो मे अस्तु सदाशिवो इति ध्यात्वा रुद्रगायत्रीदा शक्ति जपेत् ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ओम नमस्करोमि श्री नमः हर हर महादेव शंभो शंकर नमः शिवाय पुरां पूजां करिष्ये तत्र आच्छादयामि सावलीजयामि नृत्यं दर्शयामि गीतं भावयामि आन्दोलिकानारोहयामि अश्वनारोहयामि गजानारोहयामि समसराजोपचार देव्योपचार भक्त्योपचार शक्त्योपचार मंत्रोपचार पूजं समर्पयामि क्षमा प्रार्थना यस्य स्मृता स्मृत्या च नमोक्त्यतवा यस्य स्मृत्या च नमोक्त्या तव पूजां क्रियादिषु मूढं सम्पूर्णतां याति सन्यो वन्दे याति सद्यो वन्दे महेश्वरं मन्त्रहीनं क्रियाहीनं भक्तिहीनं महेश्वर यत्पूजितं मया देव परिपूर्णं तदास्तु ते ओम अनाय तद्योजादिदीन ध्यानहावाहनादि षोडशोपचार पूजयां भगवान् सर्वात्मा श्री पंचप्रणस्य स्वामिने सुप्रीतर्पदं सुप्रसन्नो भवतो भवन्तु एतत्फलं परमेश्वरार्पणमस्तु उत्तरचण्डीश्वराय नमः माल्यं विसृज्यां तीर्थम् अकालमृत्युहरणं सर्वव्याधिनिवारणं समस्तपापक्षयं शिवपादोदकं पावनं शुभम् ओम इतिं त्रिवारं वेत्वा शिवनिर्माल्यं भूपविल्वदलं वा दक्षिणे कर्णे धारयतु ओम शान्ति शान्ति शान्ति
ఉందా మీ దగ్గర? పూజ చేసినప్పుడు దాన్ని ఆమె మంత్రాన్ని పడుతున్నప్పుడు కూడా మామూలు పూజ